श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः वाच्यार्थः यदा विधिरूपः भवति तदा प्रतीयमानः प्रतिषेधरूपः भवति इत्यस्य उदाहरणं दृष्टम्। इदानीं वाच्यार्थः यदा प्रतिषेधरूपः वर्तते तदा प्रतीयमानः विधिरूपः कथं भवति इत्यस्य उदाहरणं पश्यामः। श्वश्रूरत्र निमज्जति अत्राहं दिवसकं प्रलोकय मा पथिक रात्र्यन्धक इत्यपि अस्ति। शय्यायामावयोः निमङ्क्ष्यसि इति अस्ति। श्वश्रूः अत्र निमज्जति, अत्र अहं दिवसकं प्रलोकय, हे पथिक हे रात्र्यन्ध आवयोः शय्यायां मा निमङ्क्ष्यसि। अत्र नाम अस्मिन् शयने, श्वश्रूः नाम पत्युः माता, निमज्जति निमज्जति इत्युक्ते इदानीं जले यथा निमज्जनं भवति तथा गाढनिद्रायां भवति। मध्ये तस्याः जागरणं न भवति इत्यर्थः। अत्र नाम अस्मिन् शयने अहं दिवसकं दिवसे एव एतत् सर्वं प्रलोकय, सम्यक्तया अवलोकय, चित्ते धारय। अहं कुत्र शयनं करोमि, मम श्वश्रूः कुत्र शेते, एतत् सर्वमपि दिवसे एव सम्यक् दृष्ट्वा चित्ते धारय। किमर्थं? हे रात्र्यन्ध पथिक, भवान् पथिकः अस्ति, पुनः रात्र्यन्धः, रात्रौ किमपि द्रष्टुं न शक्नोति। केषाञ्चन रात्र्यन्धता भवति, नाम किञ्चित् प्रदोषसमयः आगच्छति चेत् ते किमपि द्रष्टुं न शक्नुवन्ति। रात्रौ तु अन्धत्वं सर्वेषां भवत्येव। रात्रौ गाढरात्रौ यः कोऽपि यत्किमपि द्रष्टुं न शक्नोति प्रदीपं विना। तथापि रात्र्यन्धता इति कश्चन रोगः। किञ्चित् अन्धकारः भवति चेदपि ते द्रष्टुं न शक्नुवन्ति। ते तादृशाः रात्र्यन्धकाः इति उच्यन्ते। तत्र रतौन्धी इति हिन्दीभाषायाम् उच्यते, प्रायः न जानामि सम्यक्। एतद् रोगग्रस्तः जनः दिवसे तु पश्यति, रात्रौ न पश्यति, अतः रात्र्यन्ध इत्युक्तम्। अत्र लोचनकाराः लिखन्ति यत् रात्रौ अन्धीभूतः इति। एवम् आवयोः नाम मम श्वश्रुवाः च शय्यायां शयनयोः मा शयिष्ठाः आगत्य शयनं मा कुरु। अत्र अस्य पद्यस्य भावार्थः एवमस्ति। कामपि प्रोषितपतिकाम् इत्युक्ते यस्याः पतिः प्रवासे निरतः, नाम बहिर्गतवान्, प्रवासार्थं गतवान्, सा प्रोषितभर्तृका अथवा प्रोषितपतिका इति उच्यते। तां तरुणीम् अवलोक्य कश्चन पथिकः कामासक्तः भूत्वा सुरतक्रियां कर्तुम् इष्टवान्। तदानीं तस्य प्रणयं स्वीकुर्वती सा तरुणी दिवसे तदाचरितुं निषेधयन्ती रात्रौ शयितुं प्रतिजानीते। हे पथिक, अत्र मे श्वश्रूः शेते, सा गाढनिद्रायां भवति, अत्र अहम् अस्मि इति दिवसे एव अवलोकय। रात्रौ आवयोः शय्यायां मा शयिष्ठाः इति वदति। एतत्तु वस्तुतः प्राकृतपद्यमस्ति। प्राकृते मह इति निपातः आवयोः इत्यर्थे वर्तते, ममार्थे नास्ति, मम इत्यर्थे नास्ति। यदि सा युवतिः ममार्थे प्रयोगं कुर्यात् तदा तस्याः श्वश्रूः शङ्कताम्,
यत् इयं युवानं स्वशय्यायामेव पतनात् कथं निषेधति, रात्र्यन्धकस्तु ममापि शय्यायां पतितुं शक्यते, अत एव अत्र अहम् अत्र श्वश्रूः इति उक्तवती इति। अत एव अत्र मह इति आवयोः इत्यर्थे प्रयुक्तम्। द्वयोरपि शय्यां प्रदर्शयति सा, केवलं स्वकीयशय्यामेव प्रदर्शयति चेत् मम शय्यां प्रत्येव आगच्छ इति उक्तं भवति, तद् श्वश्रूः ज्ञातुं शक्नोति। अत एव सा श्वश्रुवाः शय्यामपि दर्शयति। मह इति निपातः अनेकार्थवृत्तिः वर्तते, अतः अत्र आवयोः इत्यर्थे अस्ति, न तु मम इति। अत एव एवं वचनमेव शङ्काकारी भवेदिति प्रच्छन्नकामुक अभ्युपगमः न स्यादिति लोचनकारः अत्र स्पष्टीकरोति। अत्र वाच्यार्थः मा निमङ्क्ष्यसि इति निषेधरूपः। तर्हि व्यङ्ग्यार्थः कः? ममैव शय्यायां शयिष्ठाः इति विधिरूपः। अत्र विधिः न निमन्त्रणरूपः। नाम स्पष्टं सा न उक्तवती खलु, मम शय्यामेव आगच्छ इति तु निमन्त्रणं न दत्तवती स्पष्टतया। अतः विधिः अत्र निमन्त्रणरूपः नास्ति। तस्याः नायिकायाः मानमर्दनं भवति यदि सा मम शय्यायामेव आगच्छ इति स्पष्टं निमन्त्रणं ददाति चेत् तस्याः मानः गच्छति। अतः तथा नास्ति। अत्र पथिकः स्वयमेव विकाराकुलः भूत्वा रन्तुं कामयते इत्येतत् सर्वं रात्र्यन्धक इति सम्बोधनेन प्रतीयते। अपि च रात्र्यन्धकपदं पथिकस्य सम्भाव्यमानेन विकारेण व्याकुलतां सूचयति। अन्यथा रात्र्यन्धक इति पदं निष्प्रयोजनं भवति, सः अर्थः यदि नास्ति। पथिकः रात्र्यन्धः अस्ति इति निश्चितं नास्ति। यदसौ निशि न पश्यति, दिवसे तु पश्यत्येव। नायिकया सह अस्य योगः दिवसे जातः, न तु रात्रौ। दिवसे आगत्य खलु सः स्व इच्छां प्रकटितवान्। नायिकायाः अयं पूर्वपरिचितः अपि नास्ति। अत एव पथिक इति उक्तं खलु तया। पथिक इति सम्बोधनस्य स एव अर्थः। न च कश्चित् कामुकः कामुकीं प्रति स्वीयं दोषं प्रस्तौति रागानुदयप्रसङ्गोदयात्। इदानीं मम एवं रोगः अस्ति, अहम् एवम् असमर्थः अस्मि इत्यादि ये केऽपि वदन्ति वा? न वदन्ति। अत एव मम रात्रौ अन्धत्वमस्ति इति सः न वदति तां प्रति। तथा वदति चेत् रागः एव, अनुरागः एव न उदेति। अभिनवगुप्तपादाः एवं विवृण्वन्ति एतत्। रात्र्यन्धेति समुचितसमयसम्भाव्यमानविकाराकुलितत्वं ध्वनितम् इति। अत्र भट्टनायकः एवं वदति। भट्टनायकः वस्तुतः व्यञ्जनाविरोधी वर्तते। अत्र विधिरूपार्थः शाब्द एव इति तस्य मतम्। अस्यां गाथायां श्वश्रूरत्र निमज्जति इत्येतद् यदस्ति तत्र प्रयुक्तं मह इति पदेन अभिनयविशेषबलेन आत्मनो दशायाः निवेदनमेव सूच्यते इति सः वदति। अतः निषेधेन एतदभ्युपगमनमपि शाब्दं स्वीकर्तव्यम्। लोचने पूर्वपक्षतया लिखितमस्ति यत् अहमित्यभिनयविशेषेण आत्मदशा वेदनात् शाब्दमेतदपि इति। अस्य समाधानम् एवं वक्तुं शक्यते यत् महापदस्य अभ्युपागमनरूपः अर्थः साक्षात् शाब्दः नास्ति, अपि तु काकुबलेन एवं प्रतीयते। वस्तुतः ध्वननव्यापार एव अत्र स्वीकरणीयः। पद्ये अत्ता इति पदं प्रयत्नपूर्वकं सम्भावितस्य अनिभृतसम्भोगस्य परिहारार्थं प्रदत्तमस्ति। यद्यपि त्वं कामप्रहारजर्जरितहृदयः असि, केनापि प्रकारेण न उपेक्षणीयः असि, तथापि किं करोमि? पापः दिवसः न च सम्भोगाय उचितः।
एतदेव खलु संस्कृतौ अपि वर्तते। इत्युक्ते दिवा समागमः निषिद्ध एव, एतदेव व्यज्यते तत्र तस्याः वचसि। अत्राहं दिवसकं प्रलोकय इत्यनेन च न हि त्वां सर्वथा अपेक्षे, यतः अत्रैव अहमपि अन्यतः न गच्छामि। तद् यावद् रजनी नायाति तावत् माम् अवलोक्य स्वकीयं दुर्दिनम् अतिवाहय, नाम यापय इत्यर्थः।